अथ श्रीगजेन्द्रमोक्षः। श्रीसुक उवाच। एवं व्यवसितो बुद्ध्या समाधाय मनोहृदि जजाप परमं जाप्यं प्राग्जन्यन्मन्यनुशिक्षितम्। श्रीगजेन्द्र उवाच। ॐ नमो भगवते तस्मै यतये तच्छिदात्मकम् पुरुषायादिबीजाय परेशायाभिधीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात्परस्माच्च परः तं प्रपद्ये स्वयंभुवम् यस्वात्मनीदं निजमाययार्पितं क्वचिद्विभातं क्व च तत्तिरोहितम् अविद्धदृक्साक्षुभयं तदीक्षते स आत्ममूलोऽवतु मां परात्परः। कालेन पञ्चत्वमितेषु कृत्ससो लोकेषु पालेषु च सर्वहेतुषु तमस्तदासीद्गहनं गभीरम् यस्तस्य पारेऽभिविराजते विभुः न यस्य देवा ऋषयः पदं विदुः जन्तुः पुनः कोऽर्हति गन्तुमीरितम् यथा नटस्याकृतिभिर्विचेष्टतो दुरच्चयायानुक्रमणः समावतु दिदृक्षवो यस्य पदं सुमङ्गलम् विमुक्तसङ्गा मुनयः सुसाधवः चरन्त्यलोकव्रतमव्रणं वने भूतात्मा भूता सुहृदः समे गतिः न विद्यते यस्य च जन्म कर्म वा न नामरूपे गुणदोष एव वा तथापि लोकाच्चयसम्भवाय यः स्वमायातान्यनुकालमुच्यति तस्मै नमः परेशाय ब्रह्मणे अनन्तशक्तये अरूपायोरुरूपाय नम आश्चर्यकर्मणे नम आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदूराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्म्येण विपश्चिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय गूढाय गुणधर्मिणे निर्विशेषाय सौम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये नमः सर्वेन्द्रियगुणद्रष्टे सर्वप्रत्ययहेतये असताच्छाययोक्ताय सदाभासाय ते नमः नमो नमस्तेऽखिलकारणाय निष्कारणायाद्भुतकारणाय सर्वागमाम्नाय महानवाय नमोपवर्गाय परायणाय गुणार्णच्छिन्नचिदुष्मपाय तक्षोभविस्फूर्जितमानसाय नैष्कर्म्यभावेन निवर्तितागम स्वयं प्रकाशाय नमस्करोमि मादृक्प्रपन्नपशुपाशविमोक्षणाय मुक्ताय भूरि करुणाय नमो ललाय स्वांसेन सर्वतन्भृन्ममसि प्रतीतप्रत्यघ्रिसे भगवते बृहते नमस्ते आत्मात्मजाप्तगृहवित्तजनेषु सक्तैः दुष्प्रापणाय गुणसङ्गविवर्जिताय मुक्तात्मभिः स्वहृदये परिभाविताय ज्ञानात्मने भगवते नमो ईश्वराय यं धर्मकामार्थविमुक्तिकामां भजन्त इष्टाङ्गतिमाप्नुयन्ति किं त्वाशिशोराच्चपि देहमव्ययं करोतु मेधभृदयो विमोक्षणम् एकान्तिनो यस्य न कञ्चनार्थं वाञ्छन्ति यैवै भगवत्प्रपन्नाः अच्युद्भुतं तच्चरितं सुमङ्गलं गायन्त आनन्दसमुद्रमग्नाः
तमक्षरं ब्रह्म परं परेशम् अव्यक्त आध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूरम् अनन्तमाद्यं परिपूर्णमीडे यस्य ब्रह्मोदयादेव वेदालोकाश्चराचराः नामरूपविभेदेन फल्व्याचकलया कृताः यथाचिशोऽग्ने सवितुर्गभस्तयो निर्यान्ति संयात् सकृत्सरोषिषः तथा यतोऽयं गुणसम्प्रवाहो बुद्धिर्मनः खानि शरीरसर्गाः स वै न देवासुरमर्त्यतिर्यक् न स्त्री न षण्डो न पुमान् न जन्तुः नायं गुणः कर्म न सन्निचासन् निषेधशेषो जयतादशेषः जिजीविषेनाहमुहामि या किम् अन्तर्बहिश्चावृतयो भयोन्या इच्छामि कालेन यस्य विप्लवस्य स्तस्यात्मलोकावरणस्य मोक्षणम् सोऽहं विश्वसृजं विश्वम् अविश्वं विश्ववेधसं विश्वात्मानमजं ब्रह्म प्रणतोऽस्मि परं पदं योगिरन्धितकर्माणो हृदि योगविभाविते योगिनोऽयं प्रपश्यन्ति योगी तं नतोऽस्म्यहं नमो नमस्तुभ्यमसह्यवेगः शक्तित्रयायाखिलधीगुणाय प्रपन्नपालाय दुरन्तशक्तये कदिन्द्रियाणामनवाप्यवर्त्मने नायं वेद स्वमात्मानं यच्छक्त्याहं धिया हतः तं दुरच्चया माहात्म्यं भगवन्तं जितोऽस्म्यहम् श्रीशुक उवाच एवं गजेन्द्रमुपवर्णितनिर्विशेषम् ब्रह्मादयो विविधलिङ्गविदाभिमानाः नैतो यदोपससृपुर्निखिलात्मकत्वात् तत्राखिलामरमयो हरिराविरासीत् तं तद्वार्तमुपलभ्य जगन्निवासः स्तोत्रं निशम्य दिविजै सह संस्तिवद्भिः छन्दोमयेन गरुडेन सवूह्यमानः श्चक्रायुधोऽभ्यगमदासु यतो गजेन्द्रः सोऽन्तः सरस्युरुबलीन गृहीत आर्तो दृष्ट्वा गरुत्मतिहरिङ्ख उपात्तचक्रम् उक्षिप्य साम्बुजकरं गिरिमाह कृच्छा नारायणखिलगुरो भगवन्नमस्ते तं वीक्ष्य पीडितमजः सहसावतीर्यः तङ्ग्राहमासु सरसः कृपयोज्जहारः ग्राहादिपाटितमुखादरिणा गजेन्द्रम् सम्पश्यतां हरिरमूमुचदिश्रियाणाम् इति श्रीगजेन्द्रमोक्षणम्।